मुलांनो, आज आपण भगवद्गीतेतील 12वा अध्याय म्हणायला शिकणार आहोत. दररोज आपण 2 श्लोकांचे संथा पद्धतीने अध्ययन करणार आहोत. आज आपण 3रा आणि 4था श्लोक म्हणूया. मी म्हणणार, त्यानंतर माझ्या मागे तुम्ही म्हणायचे. चला तर मग करूया सुरुवात. एत्वक्षरमनिर्देशम एत्वक्षरमनिर्देशम अव्यक्तं पर्युपासते अव्यक्तं पर्युपासते एत्वक्षरमनिर्देशम अव्यक्तं पर्युपासते एत्वक्षरमनिर्देशम अव्यक्तं पर्युपासते एत्वक्षरमनिर्देशम अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् कूटस्थमचलं ध्रुवम् सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् एत्वक्षरमनिर्देशम अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् संनियमेन्द्रियग्रामम् संनियमेन्द्रियग्रामम् सर्वत्र समबुद्धया सर्वत्र समबुद्धया संनियमेन्द्रियग्रामं सर्वत्र समबुद्धया संनियमेन्द्रियग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः सर्वभूतहिते रताः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः संनियमेन्द्रियग्रामं सर्वत्र समबुद्धयः
ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। हरे नमः, हरे नमः, हरे नमः।